तेजसे आद्याय सर्ववेदानां ऋग्वेदाय नमो नमः। कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय मङ्गलम्। श्रीगुरुभ्यो नमः। हरिः ओम्। एतायामेति पञ्चदशस्य सूक्तस्य आङ्गिरसो हिरण्यस्तूप इन्द्रस्तृष्टुपे एतायामोपगम्यन्त इन्द्रमस्माकं सुप्रमादिं वा वृधाति अनावृणः कुवियातस्य रायोगभाङ्केतं परमावर्जतेन उपेदहं धनदामप्रतीतन्युष्टान्नश्येनो वासतिं पतामि इन्द्रं नमस्यन्नोपमेभिरर्कैर्यस्तोत्रभ्यो हव्यो अस्ति यामन् निसर्वसेन इषुधीन्द्रसक्तसमर्योगाजति यस्य वष्टि चोषूर्यमान इन्द्रभूरि वामं मापणिर्भूरस्मदधिप्रवृद्धा वधीर्हिदस्यं घनिनं घनेनं एकश्चरन् नुपशाके धीरिन्द्र धनोरधि विषुणक्ते व्यायन्न यज्वानः सनका प्रेतिमीयुः पराजिच्छीर्षाववृधुस्त इन्द्रायज्वानो यज्वाभिः स्पर्धमानाः प्रयद्दिवो हरिवस्थातरुग्रणिरव्रता आधमो रोदस्यो अयोयुत्सन्ननभद्यस्य सेनामया तयन्द्रक्षितयो नवग्वाः वृषायुधो नवध्यायो निरष्टा प्रमद्भिरिन्द्राक्षितयन्द्र आयन् त्वमेतान्द्रधतो दक्षतश्चायोधयो रजस इन्द्रपारे अवादहो दिव आदस्यो मुच्चा प्रसंवतस्तो भतः शंसमावः चक्राणासः परेणहं पृथिव्याभिरण्येन मणिना शुम्भमानाः न हिन्वानासस्थितुरुस्त इन्द्रं परिस्पशो अदधात् सूर्येण पर्यदिन्द्ररोदसी उभे अबुभोजीर्महिना विश्वतस्सी अमन्यमाना अभिमन्यमानैर्ब्रह्मभिरथमोदस्योमिन्द्र न ये दिवः पृथिव्या अन्तमापर्णमायाभिर्धनदां पर्यभूवन् युजं वज्रं वृषभश्चक्र इन्द्रो निर्ज्योतिषातमासोगाजुक्षते अनुस्वधामक्षरन्नापो अस्यावर्धतमध्य आनाव्यानाम् सद्रीचीने नमना सात
तमिन्द्र ओतिष्ठेन हन्मानो हन्नभिद्यूने विद्यति देविशस्य दृढा विशृङ्गिणमभिनच्छुष्णमिन्द्राः यावत्तरो मघवन्यावदोजो वज्रेण शत्रुमवधीर्पृतन्यम् अभिसिद्धो आजिगादस्य शत्रून् वितिग्मेन वृषभेणा पुरोभेत् संवज्रेणासृजद्वृत्रमिन्द्रः प्रस्वामतिमातिरक्षाशदानः आवकुत्समिन्द्र यस्मिन् चाकं प्राभो युध्यन्तं वृषभं दशद्युम् शफच्योतो रेणुर्नक्षदद्यामुच्छ्वैद्वेदो दशाख्यायतस्थौ आवश्यमं वृषभं दुग्र्यासु क्षेत्रदेशे माघवंशृङ्गा ज्योचिदत्र तस्थिवांसो अक्रञ्छत्रो यतामधरा वेदनाकः त्रिश्चिदिति द्वादशस्य सोक्तस्य आङ्गिरसो हिरण्यस्तूपो श्रिणो जगति नवं यन्यन्ते दृष्टुभो त्रिश्चिन्नो अद्याभावदन्न वेदसा विभर्वायाम उतरातिरश्विना युवोर्यन्त्रं हिम्मेव वाससोऽभ्याजं सेन्याः भवतं मनीषिभिः त्रयः पवयो मधुवाहने रथे सोमस्य वेगामनुविश्व इद्विदुः त्रयस्कम्भासस्कभितास आरभे त्रिर्नक्तैः याथस्त्रिर्वश्विनादिवा समाने अहन्तिरवद्यगोहनात्रिरद्य यज्ञं मधूनामिमिक्षतम् त्रिर्वाजवतीरिषो अश्विना युवं दोषा अस्मभ्यमुषसश्च पिन्वतम् त्रिर्भर्तिर्यातं त्रिणौ रते जने त्रिः सुप्राव्ये त्रेधेव शिक्षतम् त्रिर्नान्यं वहतमश्विना युवं त्रिः प्रक्षो अस्मे अक्षरे एव पिन्वतम् त्रिर्नो रजिं वहतमश्विना युवं त्रिर्देवता त्रिहृतावतन्धियाः त्रिस्सौ भगत्वं त्रिहृतश्रवांसिनस्तिष्ठं वां सूरे दुहितालुहद्रथम् त्रिर्नो अश्विना दिव्यानि भेषजानि पार्थिवानि त्रिलोदत्तमभ्यः ओमानं संयोर्ममाकाय सूनवे त्रिधातु शर्मा वहतं शुभस्पति त्रिर्नो अश्विनाय धृता दिवे दिवे परित्रिधातु पृथिवीमाशायतम् त्रिस्रो सत्यारथ्या परावता आत्मे भवादस्वसाराणि गच्छतम् त्रिरश्विना सिन्धुभिः सप्तमाभिस्त्रजा आहावास्त्रेधा हविष्कृतम् तिस्रः पृथिवीरुपरि प्रवादिवो नाकम् रक्षेथेत्युभिरक्तुभिर्हितम् वा अत्री चक्रात्रिवृतो रथस्य क्वा अत्रयो बन्धुरो ये समी
पिबतं मधुपेभिरासभिः इवोर्हि पूर्वं सवितोषसोरथमृताय चित्रं घृतवन्तमिष्यति आनाः सत्यात्रिभिरेकादशैरिह देवेभिर्यातं मधुपेयामश्विना प्रायुस्तारिष्टन्नीलपांसि मृक्षतं सेधतं द्वेषो भवतं स च भुवा आनो अश्विना त्रिवृता रथेनार्वाञ्चं रयिं वाहतं सुवीरम् शृण्वन्ता वामवसे जो हवीमि वृधे च नो भवतं वाजासातो क्वयामित्येकादशर्जस्य सोक्तस्य आङ्गिरसो हिरण्यस्तूपः सविता दृष्टुपे आद्यायाश्चतुर्षु पादेषु क्रमेणाग्निमित्रा वरुणा रात्रिसवितारो देवताः आद्यानवम्यौ जगत्यौ पयाम्यग्निं प्रथमं स्वस्तये पयामि मित्रा वरुणा विहावसे पयामिरात्रिं जगतो निवेशनीं पयामि देवं सवितारमूतये आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यं च हिरण्ययेन सवितारथेन देवो याति भुवनानि पश्यन् याति देवः प्रवता यात्युद्वता याति शुभ्राभ्यां यजतो हरिभ्याम् आदेवो याति सविता परावतोपविश्वा दुहिता बाधमानः अभिवृतं कृशानैर्विश्वरूपं हिरण्यशम्यै यजतो बृहन्तम् आस्थाद्रथं सविता चित्रभानः कृष्णारजांसि तवीशीं दधानः मिजनाच्छावाशीतिपादो अख्यं रथं हिरण्यप्रमुखं वहन्तः शश्वद्विषः सवितुर्दैव्यस्योपस्थे विश्वा भुवनानि तस्थुः तिस्रोऽध्यावः सवितुर्द्वा उपस्थाम् एकायमस्य भुवने विराशात् आणिन्नरथ्यामृताधीतस्थो विहब्रवीत यभुतच्छिकेतत् विसोपर्णो अन्तरिक्षाण्यख्यद्गभीरवे असुरः सुनीतः एदानीं सूर्यः कश्चिदेतकतमान्द्यां रश्मिरस्याततानाम् अष्टौ व्यख्यत्ककुभप्रथिव्या स्त्रीधन्वयोजना सप्त सिन्धूने हिरण्याक्षः सविता देव आगाद्दधद्रत्ना दाशुषेवार्याणि हिरण्यपाणिः सविता विचर्षणि लुभेद्यावा पृथिवी अन्तरीयते अपामीवां बाधते वेति सूर्यमभिकृष्णेन रजसा ज्यामृणोति हिरण्यहस्तो
सूरः सुनीतः सुमृणीतः स्ववायात्पर्वाम् अपसेधन् रक्षसो यातु धानानस्थाद्देवः प्रतिदोषम् गृह्णानः एते पन्थाः सवितः पूर्व्यासो रेणवः सुकृता अन्तरिक्षे तेभिर्नो अद्य पतिभिः सुगेभिरक्षा च नो अधीच ब्रूहि देव प्रभो यक्वमिति विंशद्व्यचस्य सूक्तस्य घौरः कण्वोऽग्निः ऊर्ध्वभूषणैति द्वयोर्योपो बार्हत प्रगाथः प्रभो यक्वम् पूरोणाम् विशाम् देवयतीनाम् अग्निम् सूक्तेभिर्वचोभिरीमहेयम् सेमिधन्य ईळते जनासो अग्निम् दधिरसहो वृधम् हविष्मन्तो विधेमते सत्त्वन्नो अद्य सुमना इहाभिता भवाजेषु सन्त्या कृत्वा दूतम् वृणीमहे होतारम् विश्ववेदसम् हस्ते सतो विचारम् त्यर्चयो दिविस्पृशन्ति भानवाः देवासस्त्वावरोणो मित्रो अर्यमासम् दूतम् प्रज्ञविन्धते विश्वम् सो अग्ने जयति त्वया धनं यस्ते तदा शमत्याः मन्द्रो होता गृहपतिरग्ने दूतो विशामासि त्वे विश्वासङ्गतानि व्रता ध्रुवायानि देवा अकृण्वत त्वे इदग्ने सुभगे यविष्ठ्य विश्वमाहूयते हविः सत्त्वन्नो अद्य सुमना उता परं यक्षि देवान् सुवीर्याः तङ्घे मिथ्यानमस्विनवपस्वराजमासते होत्राभिरग्निम् मनुषः समिन्धतेति तिर्वांसो अतिसृधाः गन्तो वृत्रमातरम् रोदासी अपवृक्षयाय चक्रिरे भुवः कण्वे वृषाद्युम्नाहूतः कन्ददः शोकविष्टिषो संसीदस्व महाशिशोचस्व देववीतामः विधो ममग्ने अरुषम् वीयेभ्यसृज प्राशस्तदर्शतम् यन्त्वा देवासो मनवे दधुरिहयतिष्ठम् हव्यवाहना यङ्कण्वो मेध्यातिथिर्धनस्पृतय्यम् वृषायमोपस्तुतः यमग्निम् मेध्यातिचिक्कण्वा ईधृता दधी तस्य प्रेषो दीदियुस्तमिमादचस्तमग्निम् वर्धयामसि रायस्पोर्ध्विस्वधावोऽस्तिहितेऽग्ने देवेष्वाप्यम् त्वम् वाजस्य श्रुत्यस्य राजसि सनोः मृणमहासि ऊर्ध्वभूषणा ऊतये तिष्ठा देवो न सविता
प्रणीतायधञ्जिभिर्वाघद्भिर्विह्वयामहे ऊर्ध्वो नः पाह्यं वासो निकेतुना विश्वं समत्रिणन्दः पृथीना ऊर्ध्वां शरथाय जीवसे विदा देवेषु नोदुवाः पाहि नोद अग्ने रक्षसः पाहि धूर्तेरदाम्नः पाहि रीषत उत भाजिकां सतो बृहद्भानो यविष्ठ्य घनेव विश्वग्विजज्ञरावनस्तपर्जम्भयो अस्मद्धृगे यो मर्त्यः शिशीते अत्यक्तुभिर्मानः स विपुरीशता अग्निर्वौमे सुवीर्यमग्निः कण्वाय सौभागम् अग्निः प्रावन्मित्रोतमेध्यातिथिमग्निः सादावोपस्तुतम् अग्निना दुर्वशय्यतुम् परावत उग्रादेवम् हवामहे अग्निर्नायन्नवास्त्वम् बृहद्रथम् तुर्वीन्दस्य वेसः निर्त्वामग्ने मनर्दधे ज्योतिर्जनाय शश्वते दीर्घेऽथ कण्वऋतजात उक्षितो यन्नामस्यन्ति कृष्टयाः त्वेषासो अग्नेरमावन्तो अर्चयो भीमासो न प्रतीदये रक्षस्विनः सदमिद्यातुमावतो विश्वं समत्रिणन्दः क्रीडं वैति पञ्चदशर्चस्य सूक्तस्य धौरः कण्वो मरुतो गायत्री क्रीडं वशक्तो मारुतमनिर्वाणं रथे शुभम् कण्वा अभिप्रगायत ये प्रसादेभिर्वृष्टिभिः साकं वाशीभिरञ्जिभिः अजायन्तः स्वभानवः ये वा शृण्वयेषां कषाहस्तेषु यद्वदाने नियामन् चित्रमृञ्जते प्रभः श्रद्धाय धृष्वाये पेषद्युम्नाय सुष्मिने देवत्तम् ब्रह्मा गायत प्रशंसा गोश्रघ्यम् क्रीडयच्छद्धो मारुतम् जम्भेरसस्य वावृधे को भो वर्जिष्ठ आगारो दिवश्चक्मश्च धूतयः यत्सेमन्तन्नथो मथा निभो यामायमानुषो दध्र उग्राय मन्यवे जिहीतपर्वतो गिरिः येषामज्मेषु पृथिवी दुर्वा इव विश्वतीः धियायामेषु रेजते स्थिरं हि जानमेषां वयो मातर्निरेतवे यत्सेमनद्विदाशवाः उधुत्ये सोनवो गिरः काष्ठा अज्मेष्वत्नदा वाश्राभिज्ञुजातवे यञ्चिद्घातीर्घं पृथं विहो न
रक्ष्यावयन्ति यामाभिः मरुतो यद्धवो बलञ्जनाम् अचुच्यवीतना गिरीन्द्राचुच्यवीतना यद्धयान्ति मरुतः सम्भब्रुवते ध्वन्ना शृणोति कश्चिदेषाम् प्रयातशीभमाशुभिः सन्ति कन्वेषु बोधुवाः तत्रोषुमादयाध्वै अस्ति हिष्मामदाय भस्मसिष्मा भयमेषाम् विश्वम् चिदायुर्जीवसे कद्धनोनमिति पञ्चदशर्चस्य सूक्तस्य खौरः कण्वो मरुतो गायत्री कद्धनोनं काधप्रियः पिता पुत्रन्न हस्तायोः दधिध्वे वृत्तबर्हिषः क्वाणोनं गद्वो अर्थं गन्तादिवो न पृथिव्याः क्व भोगावो नरण्यन्ति क्व वः सुम्नानुव्यांसि मरुतः क्व सुविता वो विश्वानि सौभागा यद्योऽयं वृष्टिमातरो मर्ता सस्यातना सोतावो अमृतस्याते मावो मृगो न यवसे जरिता भूतजोष्यः पथायमस्य गादुपा मोषणः परा निर्दुर्हणावधीते पधीष्टदृष्णाया सह सत्यं तेषामवन्तो धन्वञ्चिरा रुद्रिया सह विहं कृण्वन्त्यभाता आश्रेव विद्युन्मीमाति वत्सन्नमातासी शक्ति यदेषां दृष्टिरसर्जी दिवाचित्तमकृण्वन्ति पर्जन्येनोदवाहेन यत्पृथिवीं विन्दन्ति अधस्वनान् मरुतां विश्वमासत्मपार्थीवम् अरेजन्तप्रमानुषाः मरुतो वेणुपाणिभिश्चित्रारोधस्वतीरणो याते मखिद्रयामभिः स्थिरावः सन्तु नेमयो रथा अश्वासयेषाम् सुसंस्कृता अभीषावः अच्छावधातना गिराजनायै ब्रह्माणस्पतिम् अग्निं मित्रन्न दर्शतम् श्लोकमास्ये पर्जन्या इव ततनः गाय गायत्रमुच्यम् वन्दः समारोतं गणं प्रेषं वानस्युभर्किणम् अस्मे वृद्धा सन्निहा प्रयतिच्छेति दशर्जस्य सूक्तस्य घौरः कण्वो मरुतो बार्हत प्रगाथः अयुजो बृहत्यस्सतो बृहद्यः प्रयतिच्छा पारावतः शोचर्णमानमस्याथ कस्य
चक्रत्वा मरुतः कस्य वर्पसाकय्या कथं धूतयः स्थिराः सन्त्वायोधा परानुदे भीडो उत प्रतिष्ठभे युष्माकमस्तु तवीशीपनीयसीमामर्त्यस्य मायिनाः परायस्थिरम् अथ नरो वर्तयाथा गुरो वियाधनबलिनः पृथिव्याशाः पर्वतानाम् न हि वः शत्रुर्विविदे अभिद्यविनभूम्याम् विषादसः युष्माकमस्तु तवीशीतना युजारुद्रा सोनोचिदाधृषे प्रवेमयन्ति पर्वतान् विविञ्चन्ति वनस्पतीन् आगतमरुतो दुर्मदा इव देवाः सर्वया विशा उपोरथेषु पृषातेन जग्धम् पृष्टिर्वहति रोहितः आभूयामाय पृथिवी जीवश्रोदवीर्भयन्तमानुषाः मक्षूतनायकं रुद्रा अभो वृणीमहे दन्तानूनन्नो वासायथा पुरेत्थ कण्वाय बिभ्युषे युष्मेषितो मरुतो मर्त्ये शित आयो नो अभ्वईशते इदयो यो दशवसा वियुष्माकाभिरूतिभिः असाभिः प्रायज्य भक्कण्वन् दधप्रचेतसः असाभिर्मरुतानाभूतिभिर्गन्ता वृष्टिन्न विद्युताः असाम्योजो विवृथा सुदानवोसा विधूतयः शवाः ऋषिद्विषे मरुतः परिमन्यव इषुन्नसृजतद्विषम् उत्तिष्ठेत्यष्टर्जस्य सोक्तस्य घौरः कण्वो ब्रह्मणस्पतिः बार्हदप्रगाथः अयुजो बृहत्यो युजः सतो बृहत्यः उत्तिष्ठ ब्रह्मणस्पते देवयन्तस्ते महे उपप्रयन्तु मरुतः सुदानव इन्द्रप्राशोर्भवासचा त्वामिद्धिसहतस्पुत्रमर्त्या उपभ्रूते धने हिते सुवीर्यम् मरुताश्वस्यन्दधीतयो वाचके प्रैतु ब्रह्मणस्पतिः प्रदेव्येतु सोमृता अच्छावीरन्नर्यम् पङ्क्तिराधसं देवा यज्ञं नायन्तु नः यो भागते ददाति सोनरं वसु सधत्ते अक्षीतिश्रवा तस्मायिणां सुवीरामाय जामहे सुप्रतोत्तिमनेहसम् प्रणोनं ब्रह्मणस्पतिर्मन्त्रं वदत्युच्यम् यस्मिन्निन्द्रो वरुणो मित्रो अर्यमा देवा ओकांसि चक्रिरे त्वमिद्वो चेमा विदधेषु शम्भो
ध्रुवम् मन्त्रम् देवानेहसम् इमाम् च वाचम् प्रतिहर्याथा नरो विश्वे द्वामावो अश्नवते को देवयन्दमश्नवज्जनम् को वृत्तबर्हिषम् प्रप्रादाश्वास्याभिरस्थिताम् सर्वावक्षयम् दधे उपक्षत्रम् चीतहन्ति राजाभिर्भये चित्सुषिरिन्दधे नास्य भक्ता नता महाधनेनार्भे अस्ति वज्रिणा यम् रक्षन्ते दिनवर्तस्य सूक्तस्य घौरः कण्वः आद्यानाम् तिसॄणाम् अन्त्यानाम् तिसॄणाम् च वर्णमित्रार्यमणः तृतीयादितिसॄणामादित्या गायत्री यम् रक्षन् प्रचेतसो वरुणो मित्रो अर्यमा नो चित्सदभ्यते जनाः यम् बाहुते विप्रतिमाम् किमर्त्यम् ऋषः अरिष्टः सर्वरेधते विदुर्गा विद्विषः पुरोघ्नन्ति राजा नयेषाम् नयन्ति दुरितातिरः सुखः पन्था अनक्षर आदित्या सऋतय्यते मात्रा अवखादो अस्ति वा यज्ञन्नयाथा नर आदित्या रुजना पथा प्रभस्सधीतये नशते सरत्नम् मर्त्यो वसु विश्वम् कोकमुदत्मना अच्छा गच्छत्यस्कृतः कथाराधामसखायस्तोमम् मित्रस्यार्यम्नः महिप्सरो वरुणस्य मा भोघ्नन्तम् मा शपन्तम् प्रतीवोचे देवयन्तम् सुम्नैरिग्ध आविवासे चतुरश्चिद्गदमानाग्निभीयातानि धातो न दोरुक्ताय स्पृहयेत् सम्पोषन्निति दशर्चस्य सोक्तस्य घौरः कण्वः पूषा गायत्री सम्पोषन्नध्वानस्तिरव्यम् हो विमुचो न पाते सक्ष्वादेव प्रणस्फुरः यो नः पोषन्न घोलिका दुष्येव आदिदेशति अपस्मतम् पथो जाहि अपत्यम् परिपन्थिनम् मुषीवाणम् हुरश्चितम् दूरमधिसृते राजा त्वम् तस्य त्वया विनोघशम् सस्य कस्याचिते पदाभितिष्ठतपूषिम् आदत्ते दस्रमन्तुमः पूषन्नवो वृणीमहे येन पितृमचोदयः अथा नो विश्वसौभगहिरण्यवाशीमत्तमा धनानि सुषणाकृति अलीनः सश्चतो नयसुगानः सुपथा कृणो पूषन् निहक्रतुम् विदः
अभिसूयवासन्नयनवज्वारो अध्वाने पूषन्निह क्रतुम् विदः शक्तिभूर्धिप्रयंसि च शिशेभिप्रास्युदरम् पूषन्निह क्रतुम् विदः न पूषणम् मेधामसि सूक्तैरभिगृह्णीमसि वसो निधस्ममीमहे श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् हरे Oh